ओम नमो वेंकटेशाय। आध्यात्मिक विशेषाणां कृते स्वागतम्। आदौ प्रधानांशाः। आर्जित सेवा चीटिकानां प्रदाने नूतन विधानं। तिरुमल क्षेत्रे भक्तेभ्यः आनुकूल्यम्। आञ्जनेयमधिरुह्य श्री वेणुगोपालस्य विहारः। कार्वेटी नगर क्षेत्रे वार्षिक ब्रह्मोत्सवः। तिरुमल तिरुपति देवस्थानस्य निर्वहणे शुभप्रदं कार्यक्रमः। विद्यार्थिभ्यः ग्रीष्म शिबिरे उत्तम मार्गदर्शनम्। तिरुमल क्षेत्रे भगवतः दर्शनार्थं विविध स्थानेभ्यः भक्ताः समायान्ति। तथैव भगवतः आर्जित सेवासु अपि शतशः भक्ताः भागं गृह्णन्ति। तेषां चीटिका प्राप्ति विषये महती समस्या वर्तते। तन्निवारणार्थं तिरुमल तिरुपति देवस्थानद्वारा लक्की डिप विधानस्य आरम्भः कृतः वर्तते। तिरुमल क्षेत्रे इतः परम् आर्जित सेवायाः चीटिकाः कंप्यूटर द्वारा रैंडम पद्धत्या प्राप्यन्ते। अस्य विधानस्य आरम्भं शनिवासरे तिरुमल क्षेत्रे अकुर्वन्। एतावत्पर्यन्तं तोमाला, अर्चना, अभिषेकं, मेल्चाट वस्त्रम् एतादृश सेवा चीटिकाः एव एतया पद्धत्या प्राप्यन्ते स्म। इतः परं सुप्रभातं, कल्याणोत्सवः, विशेषपूजा, सहस्र कलशाभिषेकः, तिरुप्पावड सेवा, निजपाद दर्शनं चीटिकाः अपि एतया पद्धत्या प्राप्स्यन्ते। एतदर्थं शनिवासरे प्रातःकाले 11 वादने अस्य कार्यक्रमस्य आरम्भम् अकुर्वन्। प्रतिदिनमपि 11 वादनतः सायंकाले 5 वादनपर्यन्तं भक्ताः तिरुमलस्य केन्द्रीय विचारणा कार्यालयस्य समीपे विद्यमाने विजया बैंक मध्ये फोटो मेट्रिक पद्धत्या विवरणां समर्पणं कुर्युः। ततः परं सायंकाले 6 वादन संदर्भे कंप्यूटर द्वारा रैंडम पद्धत्या सेवा चीटिकानां वितरणं भविष्यति। इतः पूर्वं प्रतिदिनं भक्ताः बहुकालं यावत् निरीक्षणं कुर्वन्ति स्म। इतः परं निरीक्षणं करणीयं न भवति। चीटिकानां वितरणात् परं दूरवाणीं प्रति सन्देशः प्राप्यते। अस्मिन् सन्दर्भे तिरुमल जैवो श्री के श्रीनिवासराजुवर्यः अस्य विधानस्य औचित्यं विवृणोत्। ఇంతకుముందు తెలియజేసిన విధంగానే ఈ రోజు ఉదయం 11 గంటల నుంచి కూడా మన సేవలకు సంబంధించిన కరెంట్ బుకింగ్ టికెట్లను నమోదు చేసుకుంటూ సాయంత్రం 5 గంటల వరకు 6 గంటలకు తీసే లాటరీ ద్వారా ఎలక్ట్రానిక్ లాట్ ద్వారా అలాట్మెంట్ చేసి ఆ తర్వాత 2 గంటల సేపు అంటే రాత్రి 8 గంటల లోపల వారు టికెట్ కొనుగోలు చేయడానికి తగిన ఏర్పాట్లు చేశాము. ఇప్పుడే మొదలు పెట్టడం జరిగింది. 3 కౌంటర్లలో ఈ నమోదు కార్యక్రమం జరుగుతుంది. కాబట్టి భక్తులందరూ కూడా సుప్రభాతానికి సంబంధించి, కళ్యాణానికి సంబంధించి, అదేవిధంగా వారపు సేవలైనటువంటి విశేష పూజ కావచ్చు, మన శాస్త్ర కలశాభిషేకం కావచ్చు, తిరుప్పావడే కావచ్చు, నిజపాద దర్శనం వీటికి సంబంధించి కూడా కరెంట్ బుకింగ్ టికెట్లు రేపటికి సంబంధించింది ఈ రోజు ఉదయం 11 నుంచి సాయంత్రం 5 గంటల వరకు నమోదు చేసుకోవాలని భక్తుల్ని విజ్ఞప్తి చేస్తున్నాను. तिरुमल क्षेत्रे भगवतः श्रीनिवासस्य दर्शनं भक्तेभ्यः शीघ्रं भवितुम् इतोपि अन्याम् एकां पङ्क्तिम् आयोजितवन्तः। तिरुमल तिरुपति देवस्थानस्य अधिकारिणः अस्याः व्यवस्थायाः प्रयोगं कुर्वन्तः वर्तन्ते। तिरुमल क्षेत्रे भगवतः श्रीनिवासस्य दर्शनं भक्तेभ्यः शीघ्रं भवितुं नूतन पङ्क्तेः आयोजनं तिरुमल तिरुपति देवस्थानद्वारा कृता वर्तते। प्रातःकाले 10 वादनतः सार्ध 11 वादनपर्यन्तं वयोवृद्धानां, विकलांगानां, कल्याणोत्सव भक्तानां च दर्शन व्यवस्था वर्तते। अस्मिन्नेव सन्दर्भे सामान्य भक्ताः अपि भगवतः दर्शनं प्राप्नुवन्ति। एतेन इतः पूर्वम् उक्ताः भक्ताः कष्टम् अनुभवन्ति। एतद्विचार्य तिरुमल तिरुपति देवस्थानेन नूतना काचन व्यवस्था प्रायोगात्मकतया प्रारब्धा वर्तते। शनिवासरे प्रातःकाले भगवतः आलयस्य दक्षिण रथबीदितः नूतन काचन पंक्ति आरब्धा वर्तते। अस्मिन् सन्दर्भे तिरुमल क्षेत्रस्य जैवो श्री के श्रीनिवासराजुवर्यः माध्यम प्रतिनिधिभिः सह भाषयन् एतया पंक्त्या अधिकसंख्याकाः भक्ताः भगवतः दर्शनं प्राप्नुवन्ति इत्यवोचत्। ఓం నమో వెంకటేశాయ. శ్రీవారి ఆలయానికి వచ్చే వేలాది మంది భక్తులకు ప్రతిరోజు కూడా చక్కని సులభతరమైన సౌకర్యవంతమైన దర్శనాన్ని
ప్రొవైడ్ చేయడానికి అందరం కూడా కష్టపడుతున్న సందర్భం ఇది. ఇంతకుముందు 70,000 మందికి ఎక్కువ ఇబ్బంది కలగకుండా దర్శనం చేయించగలమన్న సామర్థ్యం నుంచి 75-77,000 మంది వరకు కూడా ఇప్పుడు ఇబ్బంది పడకుండా దర్శనం చేయించే స్థితికి రాగలిగాము. నిన్న చూస్తే కూడా శుక్రవారం 11 గంటలకు కానీ సర్వదర్శనం మొదలు కాదు. అటువంటి సందర్భంలో కూడా 73,000 మందికి దర్శనం చేయించి స్వామివారికి ఇవ్వాల్సినటువంటి విశ్రాంతిని 1:30 గంటల నుంచి ఉదయం 3 గంటల వరకు ఆ 1:30 గంటల సమయం కూడా ఎట్టి పరిస్థితుల్లోనూ అటువంటిది దాన్ని మాత్రం మార్పు చేయకుండా భక్తులకు సేవలు అందిస్తున్నాము. మనం మొత్తం కూడా పరిశీలిస్తే 10 నుంచి 11:30 వరకు ఉదయం పూట మనం వదలవలసినటువంటి ఫిజికలీ ఛాలెంజ్డ్ ఓల్డ్ ఏజ్కి సంబంధించిన లైన్ కావచ్చు, కళ్యాణోత్సవానికి వెళ్లే గృహస్థులు కావచ్చు, ఈ ఇద్దరు కూడా లోపలికి పోవడంలో ఒకరేమో కళ్యాణోత్సవానికి వెళ్లే వాళ్ళ దర్శనానికి కాదు, వారు సేవకు వెళ్తున్నారు కాబట్టి దర్శనానికి సంబంధించి అక్కడ ఎవరు ఉండరు. అదేవిధంగా ఫిజికలీ ఛాలెంజ్డ్ అండ్ ఓల్డ్ ఏజ్డ్ వాళ్ళని పంపించేటప్పుడు వారు నిదానంగా నడవడం వల్ల వాళ్ళు 700 మంది వాళ్ళు వెళ్తుంటే అదే సమయంలో సుమారుగా 2,500 నుంచి 3,000 మంది నార్మల్గా భక్తులు దర్శనం చేసుకునే అవకాశం ఉన్న సందర్భం. ఈ రెండు కారణాల వల్ల మనకు ఆ 1:30 గంట సేపు 10 నుంచి 11:30 వరకు సమయం ఎక్కువగా వృధా అవుతుందని చెప్పలేము, కానీ సమయం ఎక్కువగా ఉపయోగించుకోవడానికి అవకాశం తక్కువగా ఉంది. अस्मिन् कार्यक्रमे अडिशनल सीवी एंड एसओ श्री शिवकुमार रेड्डी, आलयस्य इन्चार्ज डेप्यूटी युवो श्री वेणुगोपाल तत्प्रभृतयः उपस्थिताः आसन्. आन्ध्रप्रदेशस्य चित्तूरु जनपदे विद्यमाने कार्वेटिनगरे श्री वेणुगोपालस्वामिनः ब्रह्मोत्सवः वैभवेन प्रचलति. तिरुमल तिरुपति देवस्थानस्य निर्वहणे अत्र महता वैभवेन वार्षिकोत्सवः प्रचलति. शनिवासरे भगवतः गजवाहन सेवा, हनुमद्वाहन सेवा च अभवत्. चित्तूरु जनपदस्य कार्वेटिनगर क्षेत्रे विद्यमाने श्री रुक्मिणी सत्यभामा सहित वेणुगोपालस्वामिनः आलये तिरुमल तिरुपति देवस्थानस्य निर्वहणे वार्षिक ब्रह्मोत्सवः रमणीयतया प्रचलति. उत्सवांगतया शनिवासरे रात्रौ भगवान् विशेषाभरणैः अलंकृत सन् गजवाहनम् अधिरुह्य भक्तेभ्यः दर्शनम् अदात्. विविध वाद्य पुरस्सरं पुरवीथिकासु भगवतः वाहन सेवा रमणीयतया प्रवृत्ता. शनिवासरे प्रातः काले हनुमद्वाहन सेवा यथाविधि संप्रवृत्ता. अस्मिन् सन्दर्भे आञ्जनेयम् अधिरुह्य पुरवीथिकासु भगवान् दर्शनम् अदात्. भक्ताः कर्पूर मंगल नीराजनं समर्पितवन्तः. विविध वाहन सेवासु विविध स्थानेभ्यः समागताः भक्ताः सोत्सं भागं गृहीत्वा कर्पूर मंगल नीराजनादिकं समर्पितवन्तः. नंदनंदन वेणुनाद विनोद मुकुंद कुंददंतहास गोवर्धनधर नंदनंदन वेणुनाद विनोद मुकुंद कुंददंतहास गोवर्धनधर नंदनंदन वेणुनाद विनोद. तिरुमल तिरुपति देवस्थानस्य हिंदू धर्म प्रचार परिषत् पक्षतः शुभप्रदम् इति नाम्ना ग्रीष्म शिक्षण शिबिरं प्रचालयन्ति. अत्र विविधस्थानेभ्यः समागताः छात्राः भागं गृह्णन्ति. एतेषां कार्यक्रमाणां समाहारम् इदानीम् एकवारं पश्यामः. गुंटूरु नगरे निर्वर्त्यमाने शुभप्रदं कार्यक्रमे विद्यार्थिनः नूतनोत्साहेन भागम् अगृह्णन्. ग्रीष्मशिबिरे विद्यार्थिनः विविध स्पर्धासु अपि भागं गृह्णन्ति. विविध क्षेत्रेषु निष्णाताः निपुणाः अत्र आगत्य विद्यार्थिभ्यः मार्गदर्शनं कुर्वन्ति. तिरुमल तिरुपति देवस्थानस्य हिंदू धर्म प्रचार परिषत् पक्षतः शुभप्रदं ग्रीष्मशिबिरं महता वैभवेन कडपनगरे प्रचलति. अत्रत्य कोटिरेड्डी रामसुब्बम्म महिला डिग्री कलाशालायाम् अस्य कार्यक्रमस्य आरम्भम् अकुर्वन्. 650 विद्यार्थिनः अत्र शिक्षणं प्राप्नुवन्ति. रामायण भागवतादि विषयेषु विद्यार्थिभ्यः विवरणम् अकुर्वन्. नलगोंड जनपदस्य गौतमी जूनियर कलाशालायां शुभप्रदं ग्रीष्मशिबिरं महता वैभवेन प्रचलति. अस्मिन् सन्दर्भे ज्योति महाभागा योगा शिक्षणस्य कार्यक्रमस्य निर्वहणम् अकरोत्. अस्मिन् कार्यक्रमे विद्यार्थिनः विद्यार्थिन्यश्च महता उत्साहेन भागं गृहीतवन्तः. वंगोलु नगरे अपि शुभप्रदं कार्यक्रमः यशस्विताम् अवाप्नोत्. अस्मिन् सन्दर्भे निर्वाहकाः प्रतिनित्यं व्यायामादिकं योगासनादिकं च पाठयन्ति. विद्यार्थिनां कृते विशेष मार्गदर्शनम् अत्र प्रचलति. कडपनगरस्य SKR महिला कलाशालायां श्री रामकृष्ण मिशन हाईस्कूल मध्ये विद्यार्थिभ्यः शुभप्रदं पक्षतः विशेष कार्यक्रमाः आयोजिताः वर्तन्ते. हिंदू धर्मस्य वैशिष्ट्य विवरणं, मानवीय मौल्यानां विवरणं,
संस्कृत्यादि विषयेषु अस्मिन् सन्दर्भे विद्यार्थिभ्यः उद्बोधनं प्रचलति। कर्नूलु नगरस्य जी पुल्लय्य रवीन्द्र गुरुकुले शुभप्रदं कार्यक्रमः महता वैभवेन प्रचलति। अस्मिन् सन्दर्भे संस्कृत्यादि विषयेषु स्पष्टतया उद्बोधनम् अकुर्वन्। तिरुपति पुण्यक्षेत्रस्य श्री कोदण्डरामस्वामिनः आलये शनिवासरे सायंकाले भगवतः आन्दोलिका सेवा वैभवेन सम्प्रवृत्ता। उत्सव सन्दर्भे सीतालक्ष्मण सहितः कोदण्डरामः आन्दोलिकाम् अधिरुह्य भक्तेभ्यः दर्शनम् अदात्। भक्ताः सर्वत्र कर्पूरमङ्गल नीराजनादिकं समर्पितवन्तः। अनन्तपुर जनपदस्य यर्रदोड्डि इति ग्रामे भक्ताः गंगम्मदेव्याः पूजां निर्वर्तितवन्तः। अत्र समीपे विद्यमाने कुंट्लपल्ली, सोमेशनगर, कोटनगारिपल्ली विविध ग्रामेभ्यः भक्ताः अत्र समागत्य गंगादेव्याः पूजां निर्वर्तितवन्तः। सर्वत्र सुभिक्षार्थम् अस्य कार्यक्रमस्य निर्वहणम् अकुर्वन्। कर्नाटक राज्यस्य बಳ್ಳारी समीपे विद्यमाने संगनकल्लु ग्रामे श्री लक्ष्मी वेंकटेश्वर स्वामिनः देवालये विशेष पूजादिकं निर्वर्तितवन्तः। अस्मिन् सन्दर्भे क्षीर, दधि, मध्वादि द्रव्यैः भगवतः अभिषेकं निर्वहन्। ततः परं विविध द्रव्यैः विविध पुष्पैश्च भगवतः रमणीयम् अलङ्कारं साधितवन्तः। अस्मिन् कार्यक्रमे भक्ताः भक्तिश्रद्धाभ्याम् उपस्थिताः आसन्। దేవదుందుభులతోడ దేవతెల్లమైనాడు సేవించరు ఇదే వీడే సింగారదేవుడు. దేవదుందుభులతోడ దేవతెల్లమైనాడు సేవించరు ఇదే వీడే సింగారదేవుడు. దేవదుందుభులతోడ తేటతెల్లమైనాడు సేవించరు. शनित्रयोदशीं पुरस्कृत्य विविध स्थानेषु शनैश्चरस्य पूजां निर्वर्तितवन्तः। अस्मिन् सन्दर्भे चित्तूरु नगरस्य संतपेट समीपे विद्यमाने श्री कल्याण दक्षिणामूर्ति आलये नीलादेवी सहित शनैश्वरस्य तैलाभिषेकं निर्वहन्। तथैव भक्ताः दीपादिकं ज्वालयित्वा पूजां निर्वर्तितवन्तः। विशाखनगरस्य प्रह्लादपुरे विद्यमाने श्री उमामहेश्वर स्वामिनः आलयेपि शनित्रयोदश्याः निर्वहणम् अकुर्वन्। अस्मिन् सन्दर्भे तैलाभिषेकं निर्वर्तितवन्तः। तथैव भक्ताः नवधान्यादिकं समर्पितवन्तः। कर्नूलु जनपदस्य नन्द्यालनगरे विद्यमाने सञ्जीवनगरस्य रामालये हनुमज्जयन्त्युत्सवं महता वैभवेन निर्वहन्। प्रातःकाले भगवते पञ्चामृताभिषेकं निर्वर्तितवन्तः। ततः परं विविध फलादिकं पुष्पादिकं च समर्पितवन्तः। अस्मिन् सन्दर्भे आञ्जनेयस्य विशेषालङ्कारं निर्वर्तितवन्तः आसन्। निजामाबाद जनपदस्य बिक्कनूरु समीपे विद्यमाने श्री वीरभद्रेश्वर स्वामिनः आलयस्य वार्षिकोत्सवः यथाविधि समारब्धः। उत्सवाङ्गतया ऋत्विजः ऋत्विग्वर्णं पुण्याहवचनं नवग्रहाराधनं रुद्रहोमं च निर्वहन्। तथैव आलये विद्यमाने भगवते पञ्चामृताभिषेकं निर्वर्तितवन्तः। नमकचमकादीनां पारायणमप्यकुर्वन् धूपदीपैः भगवतः आराधनाम् अकुर्वन्। विविधस्थानेभ्यः समागताः भक्ताः भगवतः दिव्यदर्शनम् अवाप्नुवन्। प्रकाशं जनपदस्य ओङ्गोलु नगरे विद्यमाने मंगमूरु श्री पंचमुख आञ्जनेय स्वामिनः आलये हनुमज्जयन्त्युत्सवं महता वैभवेन समापितवन्तः। अस्मिन् सन्दर्भे नगरोत्सवोऽपि वैभवेन सम्प्रवृत्तः। सुवर्चला सहित पंचमुखाञ्जनेय स्वामिनः उत्सवमूर्तिं रमणीयतया अलङ्कृत्य पूजादिकं निर्वहन्। ततः परं नगरोत्सवः महता वैभवेन सुसम्पन्नः। नेल्लूरु जनपदस्य जोन्नवाड क्षेत्रे विद्यमाने कामाक्षी देव्याः आलये वार्षिक ब्रह्मोत्सवः यथाविधि प्रचलति। अस्मिन् सन्दर्भे देव्यै देवाय च विशेषवाहन सेवादिकं निर्वर्तयन्ति। अस्मिन् सन्दर्भे कामाक्षी सहितः मल्लिकार्जुनः विशेषालङ्कारेण भक्तेभ्यः दर्शनम् अदात्। शेष भूत सिंहवाहनादि सेवाः रमणीयतया सम्प्रवृत्ताः। एतेषु कार्यक्रमेषु भक्ताः भक्तिश्रद्धाभ्यां भागमगृह्णन्। आध्यात्मिक विशेषाणां समाप्तेः पूर्वं पुनरेकवारं प्रधानांशाः। आर्जित सेवा चीटिकानां प्रदाने नूतन विधानं तिरुमल क्षेत्रे भक्तेभ्यः आनुकूल्यम्। आञ्जनेयमधिरुह्य श्री वेणुगोपालस्य विहारः कार्वेटिनगर क्षेत्रे वार्षिक ब्रह्मोत्सवः।
तिरुमल तिरुपति देवस्थानस्य निर्वहणे शुभप्रदं कार्यक्रमः विद्यार्थिभ्यः ग्रीष्मशिबिरे उत्तम मार्गदर्शनम् आध्यात्मिक विशेषाः एतावता समाप्ताः। अद्य मध्याह्ने प्रसार्यमाणे तेलुगु भाषायाः आध्यात्मिक विशेषे पुनर्मिलामः। ओम नमो वेंकटेशाय।